श्री शनि राहु केतु शांति स्तोत्रम्। नमामि शनिदेवं त्वां कृष्णवर्णं शनैश्चरं सर्वाभीष्टप्रदं नित्यं पीडां मे हर भास्करी। छायापुत्रो विरूपाक्षः क्रूरकर्मा तथा यमः सर्वेऽपि दोषसङ्घाश्च विलीयन्तां शनिर्मम। नमामि राहुं देवेशं रौद्रं भयप्रदायकं यस्य कोपाद्भयं घोरं सर्वतो मे शमं कुरु। अर्धकायं महावीर्यं चन्द्रसूर्यमर्दनं राहुदोषं महाघोरं शीघ्रं नाशय सर्वदा। नमामि केतुं देवेशं ध्वजं तं चित्ररूपिणम् अनिष्टं मे परित्यज्य सौख्यं देहि गणाधिप। क्रूरं क्रूरग्रहो यश्च धूम्रोऽपि विषमो महान् केतुदोषैर्विनिर्मुक्तं जीवनं मे सुखी भवेत्। एते त्रयो महादोषा पीडयन्ति यदा नरं तदा शान्तिं प्रयच्छन्तु सर्वे ते ग्रहदेवता। त्रिकालं दोषसङ्घाश्च येऽपि जन्मनि संस्थिता ते सर्वे शममायान्तो ग्रहत्रयकृपाबलात्। दारिद्र्यं दुःखदौर्भाग्यं रोगं मृत्युभयं तथा दोषत्रयस्य शान्त्या च सर्वे नश्यन्तु रिपवः। देवास्त्रिंशत्कोटयश्च ऋषयश्च महामुनिः सर्वे ते मङ्गलं नित्यं कुर्वन्तु मम सर्वदा। नमामि शनिदेवं त्वां कृष्णवर्णं शनैश्चरं सर्वाभीष्टप्रदं नित्यं पीडां मे हर भास्करी। छायापुत्रो विरूपाक्षः क्रूरकर्मा तथा यमः सर्वेऽपि दोषसङ्घाश्च विलीयन्तां शनिर्मम। नमामि राहुं देवेशं रौद्रं भयप्रदायकं यस्य कोपाद्भयं घोरं सर्वतो मे शमं कुरु। अर्धकायं महावीर्यं चन्द्रसूर्यमर्दनं राहुदोषं महाघोरं शीघ्रं नाशय सर्वदा। नमामि केतुं देवेशं ध्वजं तं चित्ररूपिणम् अनिष्टं मे परित्यज्य सौख्यं देहि गणाधिप। क्रूरं क्रूरग्रहो यश्च धूम्रोऽपि विषमो महान् केतुदोषैर्विनिर्मुक्तं जीवनं मे सुखी भवेत्। एते त्रयो महादोषा पीडयन्ति यदा नरं तदा शान्तिं प्रयच्छन्तु सर्वे ते ग्रहदेवता। त्रिकालं दोषसङ्घाश्च येऽपि जन्मनि संस्थिता ते सर्वे शममायान्तो ग्रहत्रयकृपाबलात्। दारिद्र्यं दुःखदौर्भाग्यं रोगं मृत्युभयं तथा दोषत्रयस्य शान्त्या च सर्वे नश्यन्तु रिपवः। देवास्त्रिंशत्कोटयश्च ऋषयश्च महामुनिः सर्वे ते मङ्गलं नित्यं कुर्वन्तु मम सर्वदा। नमामि शनिदेवं त्वां कृष्णवर्णं शनैश्चरं सर्वाभीष्टप्रदं नित्यं पीडां मे हर भास्करी। छायापुत्रो विरूपाक्षः क्रूरकर्मा तथा यमः
सर्वेऽपि दोषसङ्घाश्च विलीयन्तां शनैर्मम नमामि राहुं देवेशं रौद्रं भयप्रदायकं यस्य कोपाद्भयं घोरं सर्वतो मे शमं कुरु अर्धकायं महावीर्यं चन्द्रसूर्यमर्दनं राहुदोषं महाघोरं शीघ्रं नाशय सर्वदा नमामि केतुं देवेशं ध्वजं तं चित्ररूपिणम् अनिष्टं मे परित्यज्य सौख्यं देहि गणाधिप क्रूरं क्रूरग्रहो यश्च धूम्रोऽपि विषमो महान् केतुदोषैर्विनिर्मुक्तं जीवनं मे सुखी भवेत् एते त्रयो महादोषा पीडयन्ति यदा नरं तदा शान्तिं प्रयच्छन्तु सर्वे ते ग्रहदेवता त्रिकालं दोषसङ्घाश्च येऽपि जन्मनि संस्थिता ते सर्वे शममायान्तो ग्रहत्रयकृपाबलात् दारिद्र्यं दुःखदौर्भाग्यं रोगं मृत्युभयं तथा दोषत्रयस्य शान्त्या च सर्वे नश्यन्तु रिपवः देवास्त्रिंशत्कोटयश्च ऋषयश्च महामुनिः सर्वे ते मङ्गलं नित्यं कुर्वन्तु मम सर्वदा नमामि शनिदेवं त्वां कृष्णवर्णं शनैश्चरं सर्वाभीष्टप्रदं नित्यं पीडां मे हर भास्करी छायापुत्रो विरूपाक्षः क्रूरकर्मा तथा यमः सर्वेऽपि दोषसङ्घाश्च विलीयन्तां शनैर्मम नमामि राहुं देवेशं रौद्रं भयप्रदायकं यस्य कोपाद्भयं घोरं सर्वतो मे शमं कुरु अर्धकायं महावीर्यं चन्द्रसूर्यमर्दनं राहुदोषं महाघोरं शीघ्रं नाशय सर्वदा नमामि केतुं देवेशं ध्वजं तं चित्ररूपिणम् अनिष्टं मे परित्यज्य सौख्यं देहि गणाधिप क्रूरं क्रूरग्रहो यश्च धूम्रोऽपि विषमो महान् केतुदोषैर्विनिर्मुक्तं जीवनं मे सुखी भवेत् एते त्रयो महादोषा पीडयन्ति यदा नरं तदा शान्तिं प्रयच्छन्तु सर्वे ते ग्रहदेवता त्रिकालं दोषसङ्घाश्च येऽपि जन्मनि संस्थिता ते सर्वे शममायान्तो ग्रहत्रयकृपाबलात् दारिद्र्यं दुःखदौर्भाग्यं रोगं मृत्युभयं तथा दोषत्रयस्य शान्त्या च सर्वे नश्यन्तु रिपवः देवास्त्रिंशत्कोटयश्च ऋषयश्च महामुनिः सर्वे ते मङ्गलं नित्यं कुर्वन्तु मम सर्वदा नमामि शनिदेवं त्वां कृष्णवर्णं शनैश्चरं सर्वाभीष्टप्रदं नित्यं पीडां मे हर भास्करी छायापुत्रो विरूपाक्षः क्रूरकर्मा तथा यमः सर्वेऽपि दोषसङ्घाश्च विलीयन्तां शनैर्मम नमामि राहुं देवेशं रौद्रं भयप्रदायकं यस्य कोपाद्भयं घोरं सर्वतो मे शमं कुरु अर्धकायं महावीर्यं
चन्द्रसूर्यमर्दनं राहुदोषं महाघोरं शीघ्रं नाशय सर्वदा नमामि केतुं देवेशं ध्वजं तं चित्ररूपिणम् अनिष्टं मे परित्यज्य सौख्यं देहि गणाधिप क्रूरं क्रूरग्रहो यश्च धूम्रोऽपि विषमो महान् केतुदोषैर्विनिर्मुक्तं जीवनं मे सुखी भवेत् एते त्रयो महादोषा पीडयन्ति यदा नरं तदा शान्तिं प्रयच्छन्तु सर्वे ते ग्रहदेवता त्रिकालं दोषसङ्घाश्च येऽपि जन्मनि संस्थिता ते सर्वे शममायान्तो ग्रहत्रयकृपाबलात् दारिद्र्यं दुःखदौर्भाग्यं रोगं मृत्युभयं तथा दोषत्रयस्य शान्त्या च सर्वे नश्यन्तु रिपवः देवास्त्रिंशत्कोटयश्च ऋषयश्च महामुनिः सर्वे ते मङ्गलं नित्यं कुर्वन्तु मम सर्वदा नमामि शनिदेवं त्वां कृष्णवर्णं शनैश्चरं सर्वाभीष्टप्रदं नित्यं पीडां मे हर भास्करी छायापुत्रो विरूपाक्षः क्रूरकर्मा तथा यमः सर्वेऽपि दोषसङ्घाश्च विलीयन्तां शनैर्मम नमामि राहुं देवेशं रौद्रं भयप्रदायकं यस्य कोपाद्भयं घोरं सर्वतो मे शमं कुरु अर्धकायं महावीर्यं चन्द्रसूर्यमर्दनं राहुदोषं महाघोरं शीघ्रं नाशय सर्वदा नमामि केतुं देवेशं ध्वजं तं चित्ररूपिणम् अनिष्टं मे परित्यज्य सौख्यं देहि गणाधिप क्रूरं क्रूरग्रहो यश्च धूम्रोऽपि विषमो महान् केतुदोषैर्विनिर्मुक्तं जीवनं मे सुखी भवेत् एते त्रयो महादोषा पीडयन्ति यदा नरं तदा शान्तिं प्रयच्छन्तु सर्वे ते ग्रहदेवता त्रिकालं दोषसङ्घाश्च येऽपि जन्मनि संस्थिता ते सर्वे शममायान्तो ग्रहत्रयकृपाबलात् दारिद्र्यं दुःखदौर्भाग्यं रोगं मृत्युभयं तथा दोषत्रयस्य शान्त्या च सर्वे नश्यन्तु रिपवः देवास्त्रिंशत्कोटयश्च ऋषयश्च महामुनिः सर्वे ते मङ्गलं नित्यं कुर्वन्तु मम सर्वदा नमामि शनिदेवं त्वां कृष्णवर्णं शनैश्चरं सर्वाभीष्टप्रदं नित्यं पीडां मे हर भास्करी छायापुत्रो विरूपाक्षः क्रूरकर्मा तथा यमः सर्वेऽपि दोषसङ्घाश्च विलीयन्तां शनैर्मम नमामि राहुं देवेशं रौद्रं भयप्रदायकं यस्य कोपाद्भयं घोरं सर्वतो मे शमं कुरु अर्धकायं महावीर्यं चन्द्रसूर्यमर्दनं राहुदोषं महाघोरं शीघ्रं नाशय सर्वदा नमामि केतुं देवेशं ध्वजं तं चित्ररूपिणम् अनिष्टं मे परित्यज्य सौख्यं देहि गणाधिप
क्रूरं क्रूरग्रहो यश्च धूम्रोऽपि विषमो महान् केतुदोषैर्विनिर्मुक्तं जीवनं मे सुखी भवेत् एते त्रयो महादोषा पीडयन्ति यदा नरं तदा शान्तिं प्रयच्छन्तु सर्वे ते ग्रहदेवता त्रिकालं दोषसङ्घाश्च येऽपि जन्मनि संस्थिता ते सर्वे शममायान्तो ग्रहत्रयकृपाबलात् दारिद्र्यं दुःखदौर्भाग्यं रोगं मृत्युभयं तथा दोषत्रयस्य शान्त्या च सर्वे नश्यन्तु रिपवः देवास्त्रिंशत्कोटयश्च ऋषयश्च महामुनिः सर्वे ते मङ्गलं नित्यं कुर्वन्तु मम सर्वदा नमामि शनिदेवं त्वां कृष्णवर्णं शनैश्चरं सर्वाभीष्टप्रदं नित्यं पीडां मे हर भास्करी छायापुत्रो विरूपाक्षः क्रूरकर्मा तथा यमः सर्वेऽपि दोषसङ्घाश्च विलीयन्तां शनैर्मम नमामि राहुं देवेशं रौद्रं भयप्रदायकं यस्य कोपाद्भयं घोरं सर्वतो मे शमं कुरु अर्धकायं महावीर्यं चन्द्रसूर्यमर्दनं राहुदोषं महाघोरं शीघ्रं नाशय सर्वदा नमामि केतुं देवेशं ध्वजं तं चित्ररूपिणम् अनिष्टं मे परित्यज्य सौख्यं देहि गणाधिप क्रूरं क्रूरग्रहो यश्च धूम्रोऽपि विषमो महान् केतुदोषैर्विनिर्मुक्तं जीवनं मे सुखी भवेत् एते त्रयो महादोषा पीडयन्ति यदा नरं तदा शान्तिं प्रयच्छन्तु सर्वे ते ग्रहदेवता त्रिकालं दोषसङ्घाश्च येऽपि जन्मनि संस्थिता ते सर्वे शममायान्तो ग्रहत्रयकृपाबलात् दारिद्र्यं दुःखदौर्भाग्यं रोगं मृत्युभयं तथा दोषत्रयस्य शान्त्या च सर्वे नश्यन्तु रिपवः देवास्त्रिंशत्कोटयश्च ऋषयश्च महामुनिः सर्वे ते मङ्गलं नित्यं कुर्वन्तु मम सर्वदा नमामि शनिदेवं त्वां कृष्णवर्णं शनैश्चरं सर्वाभीष्टप्रदं नित्यं पीडां मे हर भास्करी छायापुत्रो विरूपाक्षः क्रूरकर्मा तथा यमः सर्वेऽपि दोषसङ्घाश्च विलीयन्तां शनैर्मम नमामि राहुं देवेशं रौद्रं भयप्रदायकं यस्य कोपाद्भयं घोरं सर्वतो मे शमं कुरु अर्धकायं महावीर्यं चन्द्रसूर्यमर्दनं राहुदोषं महाघोरं शीघ्रं नाशय सर्वदा नमामि केतुं देवेशं ध्वजं तं चित्ररूपिणम् अनिष्टं मे परित्यज्य सौख्यं देहि गणाधिप क्रूरं क्रूरग्रहो यश्च धूम्रोऽपि विषमो महान् केतुदोषैर्विनिर्मुक्तं जीवनं मे सुखी भवेत् एते त्रयो महादोषा पीडयन्ति यदा नरं तदा शान्तिं प्रयच्छन्तु
सर्वे ते ग्रहदेवता त्रिकालं दोषसङ्घाश्च येऽपि जन्मनि संस्थिता ते सर्वे सममायान्तो ग्रहत्रयकृपाबलात् दारिद्र्यं दुःखदौर्भाग्यं रोगं मृत्युभयं तथा दोषत्रयस्य शान्त्या च सर्वे नश्यन्तो रिपवः देवास्त्रिंशत्कोटयश्च ऋषयश्च महामुनिः सर्वे ते मङ्गलं नित्यं कुर्वन्तु मम सर्वदा नमामि शनिदेवं त्वां कृष्णवर्णं शनैश्चरं सर्वाभीष्टप्रदं नित्यं पीडां मे हर भास्करी छायापुत्रो विरूपाक्षः क्रूरकर्मा तथा यमः सर्वेऽपि दोषसङ्घाश्च विलीयन्तां शनिर्मम नमामि राहुं देवेशं रौद्रं भयप्रदायकं यस्य कोपाद्भयं घोरं सर्वतो मे शमं कुरु अर्धकायं महावीर्यं चन्द्रसूर्यमर्दनं राहुदोषं महाघोरं शीघ्रं नाशय सर्वदा नमामि केतुं देवेशं ध्वजं तं चित्ररूपिणम् अनिष्टं मे परित्यज्य सौख्यं देहि गणाधिप क्रूरं क्रूरग्रहो यश्च धूम्रोऽपि विषमो महान् केतुदोषैर्विनिर्मुक्तं जीवनं मे सुखी भवेत् एते त्रयो महादोषा पीडयन्ति यदा नरं तदा शान्तिं प्रयच्छन्तु सर्वे ते ग्रहदेवता त्रिकालं दोषसङ्घाश्च येऽपि जन्मनि संस्थिता ते सर्वे सममायान्तो ग्रहत्रयकृपाबलात् दारिद्र्यं दुःखदौर्भाग्यं रोगं मृत्युभयं तथा दोषत्रयस्य शान्त्या च सर्वे नश्यन्तो रिपवः देवास्त्रिंशत्कोटयश्च ऋषयश्च महामुनिः सर्वे ते मङ्गलं नित्यं कुर्वन्तु मम सर्वदा नमामि शनिदेवं त्वां कृष्णवर्णं शनैश्चरं सर्वाभीष्टप्रदं नित्यं पीडां मे हर भास्करी छायापुत्रो विरूपाक्षः क्रूरकर्मा तथा यमः सर्वेऽपि दोषसङ्घाश्च विलीयन्तां शनिर्मम नमामि राहुं देवेशं रौद्रं भयप्रदायकं यस्य कोपाद्भयं घोरं सर्वतो मे शमं कुरु अर्धकायं महावीर्यं चन्द्रसूर्यमर्दनं राहुदोषं महाघोरं शीघ्रं नाशय सर्वदा नमामि केतुं देवेशं ध्वजं तं चित्ररूपिणम् अनिष्टं मे परित्यज्य सौख्यं देहि गणाधिप क्रूरं क्रूरग्रहो यश्च धूम्रोऽपि विषमो महान् केतुदोषैर्विनिर्मुक्तं जीवनं मे सुखी भवेत् एते त्रयो महादोषा पीडयन्ति यदा नरं तदा शान्तिं प्रयच्छन्तु सर्वे ते ग्रहदेवता त्रिकालं दोषसङ्घाश्च येऽपि जन्मनि संस्थिता ते सर्वे सममायान्तो ग्रहत्रयकृपाबलात् दारिद्र्यं दुःखदौर्भाग्यं रोगं मृत्युभयं तथा
दोषत्रयस्य शान्त्या च सर्वे नश्यन्तु रिपवः देवास्त्रिंशत्कोटयश्च ऋषयश्च महामुनिः सर्वे ते मङ्गलं नित्यं कुर्वन्तु मम सर्वदा नमामि शनिदेवं त्वां कृष्णवर्णं शनैश्चरं सर्वाभीष्टप्रदं नित्यं पीडां मे हर भास्करी छायापुत्रो विरूपाक्षः क्रूरकर्मा तथा यमः सर्वेऽपि दोषसङ्घाश्च विलीयन्तां शनिर्मम नमामि राहुं देवेशं रौद्रं भयप्रदायकं यस्य कोपाद्भयं घोरं सर्वतो मे शमं कुरु अर्धकायं महावीर्यं चन्द्रसूर्यमर्दनं राहुदोषं महाघोरं शीघ्रं नाशय सर्वदा नमामि केतुं देवेशं ध्वजं तं चित्ररूपिणम् अनिष्टं मे परित्यज्य सौख्यं देहि गणाधिप क्रूरं क्रूरग्रहो यश्च धूम्रोऽपि विषमो महान् केतुदोषैर्विनिर्मुक्तं जीवनं मे सुखी भवेत् एते त्रयो महादोषा पीडयन्ति यदा नरं तदा शान्तिं प्रयच्छन्तु सर्वे ते ग्रहदेवता त्रिकालं दोषसङ्घाश्च येऽपि जन्मनि संस्थिता ते सर्वे शममायान्तो ग्रहत्रयकृपाबलात् दारिद्र्यं दुःखदौर्भाग्यं रोगं मृत्युभयं तथा दोषत्रयस्य शान्त्या च सर्वे नश्यन्तु रिपवः देवास्त्रिंशत्कोटयश्च ऋषयश्च महामुनिः सर्वे ते मङ्गलं नित्यं कुर्वन्तु मम सर्वदा नमामि शनिदेवं त्वां कृष्णवर्णं शनैश्चरं सर्वाभीष्टप्रदं नित्यं पीडां मे हर भास्करी छायापुत्रो विरूपाक्षः क्रूरकर्मा तथा यमः सर्वेऽपि दोषसङ्घाश्च विलीयन्तां शनिर्मम नमामि राहुं देवेशं रौद्रं भयप्रदायकं यस्य कोपाद्भयं घोरं सर्वतो मे शमं कुरु अर्धकायं महावीर्यं चन्द्रसूर्यमर्दनं राहुदोषं महाघोरं शीघ्रं नाशय सर्वदा नमामि केतुं देवेशं ध्वजं तं चित्ररूपिणम् अनिष्टं मे परित्यज्य सौख्यं देहि गणाधिप क्रूरं क्रूरग्रहो यश्च धूम्रोऽपि विषमो महान् केतुदोषैर्विनिर्मुक्तं जीवनं मे सुखी भवेत् एते त्रयो महादोषा पीडयन्ति यदा नरं तदा शान्तिं प्रयच्छन्तु सर्वे ते ग्रहदेवता त्रिकालं दोषसङ्घाश्च येऽपि जन्मनि संस्थिता ते सर्वे शममायान्तो ग्रहत्रयकृपाबलात् दारिद्र्यं दुःखदौर्भाग्यं रोगं मृत्युभयं तथा दोषत्रयस्य शान्त्या च सर्वे नश्यन्तु रिपवः देवास्त्रिंशत्कोटयश्च ऋषयश्च महामुनिः सर्वे ते मङ्गलं नित्यं कुर्वन्तु मम सर्वदा नमामि शनिदेवं त्वां कृष्णवर्णं शनैश्चरं
सर्वाभीष्टप्रदं नित्यं पीडां मे हर भास्करी छायापुत्रो विरूपाक्षः क्रूरकर्मा तथा यमः सर्वेऽपि दोषसङ्घाश्च विलीयन्तां शनैर्मम नमामि राहुं देवेशं रौद्रं भयप्रदायकं यस्य कोपाद्भयं घोरं सर्वतो मे शमं कुरु अर्धकायं महावीर्यं चन्द्रसूर्यमर्दनं राहुदोषं महाघोरं शीघ्रं नाशय सर्वदा नमामि केतुं देवेशं ध्वजं तं चित्ररूपिणम् अनिष्टं मे परित्यज्य सौख्यं देहि गणाधिप क्रूरं क्रूरग्रहो यश्च धूम्रोऽपि विषमो महान् केतुदोषैर्विनिर्मुक्तं जीवनं मे सुखी भवेत् एते त्रयो महादोषा पीडयन्ति यदा नरं तदा शान्तिं प्रयच्छन्तु सर्वे ते ग्रहदेवता त्रिकालं दोषसङ्घाश्च येऽपि जन्मनि संस्थिता ते सर्वे शममायान्तो ग्रहत्रयकृपाबलात् दारिद्र्यं दुःखदौर्भाग्यं रोगं मृत्युभयं तथा दोषत्रयस्य शान्त्या च सर्वे नश्यन्तु रिपवः देवास्त्रिंशत्कोटयश्च ऋषयश्च महामुनिः सर्वे ते मङ्गलं नित्यं कुर्वन्तु मम सर्वदा नमामि शनिदेवं त्वां कृष्णवर्णं शनैश्चरं सर्वाभीष्टप्रदं नित्यं पीडां मे हर भास्करी छायापुत्रो विरूपाक्षः क्रूरकर्मा तथा यमः सर्वेऽपि दोषसङ्घाश्च विलीयन्तां शनैर्मम नमामि राहुं देवेशं रौद्रं भयप्रदायकं यस्य कोपाद्भयं घोरं सर्वतो मे शमं कुरु अर्धकायं महावीर्यं चन्द्रसूर्यमर्दनं राहुदोषं महाघोरं शीघ्रं नाशय सर्वदा नमामि केतुं देवेशं ध्वजं तं चित्ररूपिणम् अनिष्टं मे परित्यज्य सौख्यं देहि गणाधिप क्रूरं क्रूरग्रहो यश्च धूम्रोऽपि विषमो महान् केतुदोषैर्विनिर्मुक्तं जीवनं मे सुखी भवेत् एते त्रयो महादोषा पीडयन्ति यदा नरं तदा शान्तिं प्रयच्छन्तु सर्वे ते ग्रहदेवता त्रिकालं दोषसङ्घाश्च येऽपि जन्मनि संस्थिता ते सर्वे शममायान्तो ग्रहत्रयकृपाबलात् दारिद्र्यं दुःखदौर्भाग्यं रोगं मृत्युभयं तथा दोषत्रयस्य शान्त्या च सर्वे नश्यन्तु रिपवः देवास्त्रिंशत्कोटयश्च ऋषयश्च महामुनिः सर्वे ते मङ्गलं नित्यं कुर्वन्तु मम सर्वदा नमामि शनिदेवं त्वां कृष्णवर्णं शनैश्चरं सर्वाभीष्टप्रदं नित्यं पीडां मे हर भास्करी छायापुत्रो विरूपाक्षः क्रूरकर्मा तथा यमः सर्वेऽपि दोषसङ्घाश्च विलीयन्तां शनैर्मम नमामि राहुं देवेशं
रौद्रं भयप्रदायकं यस्य कोपाद्भयं घोरं सर्वतो मे शमं कुरु अर्धकायं महावीर्यं चन्द्रसूर्यमर्दनं राहुदोषं महाघोरं शीघ्रं नाशय सर्वदा नमामि केतुं देवेशं ध्वजं तं चित्ररूपिणम् अनिष्टं मे परित्यज्य सौख्यं देहि गणाधिप क्रूरं क्रूरग्रहो यश्च धूम्रोऽपि विषमो महान् केतु दोषैर्विनिर्मुक्तं जीवनं मे सुखी भवेत् एते त्रयो महादोषा पीडयन्ति यदा नरं तदा शान्तिं प्रयच्छन्तु सर्वे ते ग्रहदेवता त्रिकालं दोषसङ्घाश्च येऽपि जन्मनि संस्थिता ते सर्वे शममायान्तो ग्रहत्रयकृपाबलात् दारिद्र्यं दुःखदौर्भाग्यं रोगं मृत्युभयं तथा दोषत्रयस्य शान्त्या च सर्वे नश्यन्तु रिपवः देवास्त्रिंशत्कोटयश्च ऋषयश्च महामुनिः सर्वे ते मङ्गलं नित्यं कुर्वन्तु मम सर्वदा नमामि शनिदेवं त्वां कृष्णवर्णं शनैश्चरं सर्वाभीष्टप्रदं नित्यं पीडां मे हर भास्करी छायापुत्रो विरूपाक्षः क्रूरकर्मा तथा यमः सर्वेऽपि दोषसङ्घाश्च विलीयन्तां शनैर्मम नमामि राहुं देवेशं रौद्रं भयप्रदायकं यस्य कोपाद्भयं घोरं सर्वतो मे शमं कुरु अर्धकायं महावीर्यं चन्द्रसूर्यमर्दनं राहुदोषं महाघोरं शीघ्रं नाशय सर्वदा नमामि केतुं देवेशं ध्वजं तं चित्ररूपिणम् अनिष्टं मे परित्यज्य सौख्यं देहि गणाधिप क्रूरं क्रूरग्रहो यश्च धूम्रोऽपि विषमो महान् केतु दोषैर्विनिर्मुक्तं जीवनं मे सुखी भवेत् एते त्रयो महादोषा पीडयन्ति यदा नरं तदा शान्तिं प्रयच्छन्तु सर्वे ते ग्रहदेवता त्रिकालं दोषसङ्घाश्च येऽपि जन्मनि संस्थिता ते सर्वे शममायान्तो ग्रहत्रयकृपाबलात् दारिद्र्यं दुःखदौर्भाग्यं रोगं मृत्युभयं तथा दोषत्रयस्य शान्त्या च सर्वे नश्यन्तु रिपवः देवास्त्रिंशत्कोटयश्च ऋषयश्च महामुनिः सर्वे ते मङ्गलं नित्यं कुर्वन्तु मम सर्वदा नमामि शनिदेवं त्वां कृष्णवर्णं शनैश्चरं सर्वाभीष्टप्रदं नित्यं पीडां मे हर भास्करी छायापुत्रो विरूपाक्षः क्रूरकर्मा तथा यमः सर्वेऽपि दोषसङ्घाश्च विलीयन्तां शनैर्मम नमामि राहुं देवेशं रौद्रं भयप्रदायकं यस्य कोपाद्भयं घोरं सर्वतो मे शमं कुरु अर्धकायं महावीर्यं चन्द्रसूर्यमर्दनं राहुदोषं महाघोरं शीघ्रं नाशय सर्वदा नमामि केतुं देवेशं
ध्वजं तं चित्ररूपिणम् अनिष्टं मे परित्यज्य सौख्यं देहि गणाधिप क्रूरं क्रूरग्रहो यश्च धूम्रोऽपि विषमो महान् केतुदोषैर्विनिर्मुक्तं जीवनं मे सुखी भवेत् एते त्रयो महादोषा पीडयन्ति यदा नरं तदा शान्तिं प्रयच्छन्तु सर्वे ते ग्रहदेवता त्रिकालं दोषसङ्घाश्च येऽपि जन्मनि संस्थिता ते सर्वे शममायान्तो ग्रहत्रयकृपाबलात् दारिद्र्यं दुःखदौर्भाग्यं रोगं मृत्युभयं तथा दोषत्रयस्य शान्त्या च सर्वे नश्यन्तु रिपवः देवास्त्रिंशत्कोटयश्च ऋषयश्च महामुनिः सर्वे ते मङ्गलं नित्यं कुर्वन्तु मम सर्वदा नमामि शनिदेवं त्वां कृष्णवर्णं शनैश्चरं सर्वाभीष्टप्रदं नित्यं पीडां मे हर भास्करी छायापुत्रो विरूपाक्षः क्रूरकर्मा तथा यमः सर्वेऽपि दोषसङ्घाश्च विलीयन्तां शनैर्मम नमामि राहुं देवेशं रौद्रं भयप्रदायकं यस्य कोपाद्भयं घोरं सर्वतो मे शमं कुरु अर्धकायं महावीर्यं चन्द्रसूर्यमर्दनं राहुदोषं महाघोरं शीघ्रं नाशय सर्वदा नमामि केतुं देवेशं ध्वजं तं चित्ररूपिणम् अनिष्टं मे परित्यज्य सौख्यं देहि गणाधिप क्रूरं क्रूरग्रहो यश्च धूम्रोऽपि विषमो महान् केतुदोषैर्विनिर्मुक्तं जीवनं मे सुखी भवेत् एते त्रयो महादोषा पीडयन्ति यदा नरं तदा शान्तिं प्रयच्छन्तु सर्वे ते ग्रहदेवता त्रिकालं दोषसङ्घाश्च येऽपि जन्मनि संस्थिता ते सर्वे शममायान्तो ग्रहत्रयकृपाबलात् दारिद्र्यं दुःखदौर्भाग्यं रोगं मृत्युभयं तथा दोषत्रयस्य शान्त्या च सर्वे नश्यन्तु रिपवः देवास्त्रिंशत्कोटयश्च ऋषयश्च महामुनिः सर्वे ते मङ्गलं नित्यं कुर्वन्तु मम सर्वदा नमामि शनिदेवं त्वां कृष्णवर्णं शनैश्चरं सर्वाभीष्टप्रदं नित्यं पीडां मे हर भास्करी छायापुत्रो विरूपाक्षः क्रूरकर्मा तथा यमः सर्वेऽपि दोषसङ्घाश्च विलीयन्तां शनैर्मम नमामि राहुं देवेशं रौद्रं भयप्रदायकं यस्य कोपाद्भयं घोरं सर्वतो मे शमं कुरु अर्धकायं महावीर्यं चन्द्रसूर्यमर्दनं राहुदोषं महाघोरं शीघ्रं नाशय सर्वदा नमामि केतुं देवेशं ध्वजं तं चित्ररूपिणम् अनिष्टं मे परित्यज्य सौख्यं देहि गणाधिप क्रूरं क्रूरग्रहो यश्च धूम्रोऽपि विषमो महान् केतुदोषैर्विनिर्मुक्तं जीवनं मे सुखी भवेत्
एते त्रयो महादोषा पीडयन्ति यदा नरं तदा शान्तिं प्रयच्छन्तो सर्वे ते ग्रहदेवता त्रिकालं दोषसङ्घाश्च येऽपि जन्मनि संस्थिता ते सर्वे शममायान्तो ग्रहत्रयकृपाबलात् दारिद्र्यं दुःखदौर्भाग्यं रोगं मृत्युभयं तथा दोषत्रयस्य शान्त्या च सर्वे नश्यन्तो रिपवः देवास्त्रिंशत्कोटयश्च ऋषयश्च महामुनिः सर्वे ते मङ्गलं नित्यं कुर्वन्तु मम सर्वदा नमामि शनिदेवं त्वां कृष्णवर्णं शनैश्चरं सर्वाभीष्टप्रदं नित्यं पीडां मे हर भास्करी छायापुत्रो विरूपाक्षः क्रूरकर्मा तथा यमः सर्वेऽपि दोषसङ्घाश्च विलीयन्तां शनैर्मम नमामि राहुं देवेशं रौद्रं भयप्रदायकं यस्य कोपाद्भयं घोरं सर्वतो मे शमं कुरु अर्धकायं महावीर्यं चन्द्रसूर्यमर्दनं राहुदोषं महाघोरं शीघ्रं नाशय सर्वदा नमामि केतुं देवेशं ध्वजं तं चित्ररूपिणम् अनिष्टं मे परित्यज्य सौख्यं देहि गणाधिप क्रूरं क्रूरग्रहो यश्च धूम्रोऽपि विषमो महान् केतु दोषैर्विनिर्मुक्तं जीवनं मे सुखी भवेत् एते त्रयो महादोषा पीडयन्ति यदा नरं तदा शान्तिं प्रयच्छन्तो सर्वे ते ग्रहदेवता त्रिकालं दोषसङ्घाश्च येऽपि जन्मनि संस्थिता ते सर्वे शममायान्तो ग्रहत्रयकृपाबलात् दारिद्र्यं दुःखदौर्भाग्यं रोगं मृत्युभयं तथा दोषत्रयस्य शान्त्या च सर्वे नश्यन्तो रिपवः देवास्त्रिंशत्कोटयश्च ऋषयश्च महामुनिः सर्वे ते मङ्गलं नित्यं कुर्वन्तु मम सर्वदा श्रीशनिराहुकेतुशान्तिस्तोत्रम् श्रीशनिराहुकेतुदेवार्पणमस्तु।